వందే సంస్కృత మాతరం సర్వేభ్యః సుప్రభాతం స్వస్తిశ్రీ శార్వరి ఫాల్గుణ బహుళ ఏకాదశ్యాః గురువాసరస్య తదను ఏకవింశత్యుత్తర ద్విసహస్రతమ వర్షస్య ఏప్రిల్ అష్టమ దినాంకస్య వార్తాసు భవతాం సర్వేషాం హార్దం స్వాగతం. ఇయం సంస్కృత భారతి తెలంగాణ. సంప్రతి వార్తాః శ్రూయంతాం. ప్రవాచకః రామప్రసాదః. వార్తా సంపాదకః श्री सामलमोहन. अद्यतन वार्ता. भारत राजधान्यां देहल्यां परह्यः एकः विवाहः पूर्णतया पर्यावरण हितरूपेण संपन्नः. माधुरी बलौडी नाम्नः वध्वाः चिंतनानुगुणं वरः विद्युत द्विचक्रिकया शोभायात्रां कृत्वा विवाहस्थानं प्राप्तवान्. तदनन्तरं वधूवरौ माले परस्परं धृत्वा विवाहं कृतवन्तौ. अस्मिन् विवाहे उपायनानि न स्वीकृतवन्तः. यतः उपायनानि सामान्यतया प्लास्टिक पदार्थेन निर्मान्ति इति. तमिलनाडु केरला पश्चिम बंगाल पुदुचेरी इत्यादिषु राज्येषु विधानसभा निर्वाचनानि परह्यः प्रशांततया समाप्तानि. एतेषु राज्येषु सामान्यतया 70% मतदानं जातम् आसीत्. एतेषां निर्वाचनानां फलितांशान् आगामि मे मासस्य द्वितीयदिनाङ्के प्रकटयिष्यामः इति च निर्वाचनसञ्चालनसमितिः ह्यः सूचितवती. भारतप्रधानि श्रीमान् नरेंद्र मोदी महोदयः ह्यः अंतर्जाल माध्यमेन संचालिते परीक्षा पे चर्चा कार्यक्रमे छात्राणां प्रश्नानां उत्तराणि दत्तवान्. तथैव परीक्षार्थं गन्तारः छात्राः सैनिकाः इव धैर्येण भवेयुः. मातापितरः अध्यापकाश्च पठनविषये छात्राणां पीडनं न कुर्युः इत्येवं सूचितवान्. छत्तीसगढ़ राज्ये रायपुर परिसर प्रांतेषु करोनायाः अतिव्याप्तेः कारणात् श्वः आरभ्य अस्य मासस्य 19 दिनांकपर्यन्तं 11 दिनानि यावत् संपूर्ण लॉकडाउन समस्थापयितुं राज्य सर्वकारः ह्यः निर्णयं स्वीकृतवान्. आंध्रप्रदेशस्य तिरुमलक्षेत्रे करोनायाः अतिव्याप्तेः कारणात् आगामि सोमवासरात् आरभ्य श्री श्रीनिवासस्य सर्वदर्शनचीटिका प्रदानं स्थगयितुं टीटीडी संस्था ह्यः निर्णयं स्वीकृतवती. तेलंगाणा सर्वकारीय जवहर बालभवन उगादि पर्वदिनं पुरस्कृत्य मन उगादि इत्यस्मिन् अंशे बालेषु विद्यमान सृजनात्मकतायाः प्रोत्साहनाय उगादि पर्वदिनस्य वैशिष्ट्यं उद्बोधनाय च पञ्चमवर्षात् 16 वर्षपर्यन्तं बालानां कृते चित्रलेखनस्पर्धाः संचालयति. एतासु भागं ग्रहीतुं इच्छुकाः 9848747432 संख्यायाः संपर्कं कुर्वन्तु. इति वार्ताः. अद्यतनं सुभाषितम्. वेदाभ्यासस्तपो ज्ञानम् इन्द्रियाणां च संयमः अहिंसा गुरुसेवा च निःश्रेयसकरं परम् भावः. वेदानां अभ्यासः चित्तशुद्धये तपसः आचरणं ब्रह्मतत्त्वस्य ज्ञानप्राप्तिः इन्द्रियाणां संयमः
अहिंसाचरणं गुरुशुश्रूषा इत्यादयः उत्कृष्ट मोक्षसाधनानि। अस्तु, श्वः प्रभाते नूतनवार्ताभिः सह पुनर्मेलिष्यामः। तावत्पर्यन्तं मङ्गलं भवतु। धन्यवादाः।